नमो भगवते रुद्राय। ॐ नं नमस्ते रुद्रमन्यवभूतोत ईशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। या त इषु शिवतमा शिवं बभूव ते धनुः। शिवा शरव्या तव तया नो रुद्रमृडय। या ते रुद्र शिवा तनूरघोरा पापकाशिनी। तया नस्तनुवासन्तमया गिरिशन्ताभिचाकशीः। यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहि पुंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक्।